श्रीमद्भागवतं चतुर्थस्कन्धः अध विंशोऽध्यायः। मैत्रेय उवाच भगवानपि वैकुण्ठ शाकं मकवता विभुः यज्ञे यज्ञपतिस्तुष्टो यज्ञभुक्तमभाषत। श्रीभगवानुवाच एष ते कार्षीद्भङ्गं हयमेधशदस्यः क्षमाभयत आत्मानम् अमुष्य शन्तुमर्गसि। श्रुतीय साधवो लोके नरदेव नरोत्तमाः नाभिदृक्यन्ति भूतेभ्यो अर्हिणात्मा कलेवरम् पुरुषा यदि मुह्यन्ते द्वादृशा देव मायया श्रम एव परं जातो दीर्घया वृद्धसेवया अदघायमिमं विद्वान् विद्या कामकर्मभिः आरब्ध इदेनैवास्मिन् प्रतिबुद्धे अनुषज्यते अशंसक्त शरीरेऽस्मिन् नमो नोद्बाधिते गृहे अपत्ये द्रविणे वापि कः कुर्यान् ममताम्बुदः एकशुद्ध स्वयं ज्योतिः निर्गुणो गुणाश्रयः सर्वगुणावृतक्षाक्षी निरात्मा आत्मा आत्मनः परः एवं छन्दमात्मानम् आत्मस्थं वेद पूरुषः नाजते प्रकृतिस्थो वे तद्गुणैः समये स्थितः यस्वधर्मेण मां नित्यं निराशी श्रद्धयान्वितः भजते सैनकैस्तस्य मनोराजन् प्रशीतते परित्यक्तगुणक्षं यक्तदर्शनो विशदाशयः शान्तिं मे समवस्थानं ब्रह्म कैवल्यमश्नुते उदासीनविवात्यक्षं द्रव्यज्ञानक्रियात्मना कूटस्थमिम् आत्मानं यो वेदाप्नोति शोभनं भिन्नस्य लिङ्गस्य गुणप्रवाहो द्रव्यक्रियाकारकचेतनात्मनः दृष्टाशु संवत्सु विभत्सु सूरयो न विक्रियन्ते मयि बद्धसौकृताः समानोत्तम मध्यमादमः सुखे च दुःखे च जितेन्द्रियाशयः मयोपक्लुब्ध अखिल लोकसंयुतो विधस्त्ववीरा किल लोकरक्षणं सेये प्रजापालनमेव राज्ञो यत्साम्बराये सुकृताशद षष्ठमंशं हर्दान् यदा कृतपुण्यप्रजानां अरक्षिता करहारोगमध्ये एवं द्विजायानो मदानुवृद्ध धर्मप्रधाने अन्यदमो विदास्याः ह्रस्वेन कालेन गृहो भयादान् दृष्टासि सिद्धान् अनुरक्तलोकः वरं च मत्कञ्चनमानवेन्द्र वृष्णीष्वदेहं गुणशीलयन्त्रितः नाहं मकैर्वै सुलभस्तभोभेर्योगेन वा यत्समचित्तवर्दी। मैत्रेयोवाच स इदं लोककुरुणा विक्ष्वक्सेनेन विश्वजित् अनुशासितया देशं शिरसा जगृहो हरेः स्पृशन्तं बाधयो प्रेम्णा प्रीतितं स्वेन कर्मणा शतक्रतं परिष्वज्य विद्वेषं विषसर्जक भगवानद विश्वात्मा मृदुलो भक्तदार्कनः समुज्जिकालया भक्त्या कृकीद चरणाम्बुजः प्रस्ताभिमुखो अभ्येनम् अनुग्रहविलम्बितः पश्यन् पद्मबला साक्षो न प्रदस्ते सुकृतः सदा।